अथ सप्तशोध्याय श्रद्धात्रय विभाग योग अर्जुन उवाच ये शास्त्र विधि मुत्सृज्य यजंते श्रद्धयान्विता निष्ठा तो कृष्ण सत्वस्तम श्री भगव सुधा देहिनाम सास्वभावजा सात्विकी राजसी चैव तामसी चेति ताम सत्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धा मयो यम पुरुषः यो यच्छद्धस्स एवसः यजन्ते सात्विका देवान् यक्षांसी राजे भूतकणाशान्ये यजंतेम सा जना अशास्त्रविहितं घोरं तप्ये तपो जंभा माम् चैवान्तः शरीरस्थम् तान् विद्यासुरनिश्चयान् आहारस्वपि सर्वस्य त्रिविधो भवति प्रियः सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहाराः सात्विक कट्वं कट्वम् लवणात्युष्ण तीक्ष्ण रूक्षविदाहिनः दुःखशोकामयप्रदाः यातयामं गत

सन्दायतु फलम् दम्भार्थमपि चैव यत् इज्यते भरत श्रेष्ठ तम् यज्ञम् विद्धि राजसम् विधिहीनम सृष्टान्नम् मन्त्रहीनम दक्षिणम् श्रद्धा विरहितम् यज्ञम् तामसम् परिचक्षते देव द्विजगुरु प्राज्ञ चर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यम् सत्यम् प्रियहितम् च यत् स्वाध्यायाभ्यसनम् चैव वाङ्मयं तप उच्यते मनःप्रसादः सौम्यत्वम् मौनमात्मविनिग्रहः भावसंशुद्धित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तम् तपस्तत् त्रिविधम् नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकम् परिचक्षते सत्कारमान पूजार्थम् तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तम् राजसम् चलमध्रुवम् ्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्साधनार्थम् वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानम् दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानम् सात्विकम् स्मृतम् यत्तु प्रत्युपकारार्थम् फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टम् तद्दानम् राजसंस्मृतम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातम् तत्तामसमुदाहृतम् ओम् तत्सदिति निर्देशः ब्रह्मणस्त्रिविध स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततम् ब्रह्मवादिनाम् तदित्यनभिसन्धाय फलम् यज्ञतपः क्रिया दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसि दाने च ते चोच्यते कर्म चैव तदर्थीयम सदित्ये वाभिधीयते अश्रद्धयाहुतम दत्तं तपस्तप्तं कृतं क्षयत असदित्युच्यते पार्थ न चत प्रेत्यनो इह ओम तत्सत इति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्मविद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो ना